श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे पञ्चत्रिंशः सर्गः। हनुमदुत्पत्तिकथा। अपृच्छत तदा रामः दक्षिणाशाश्रयं मुनिं प्राञ्जलिर्विनयोपेतः इदमाह वचोऽर्थवत्। अतुलं बलमेतद्वै वालिनो रावणस्य च न त्वेताभ्यां हनुमता समं त्वितिमतिर्मम। शौर्यं दाक्ष्यं बलं धैर्यं प्राज्ञतानयसाधनं विक्रमश्च प्रभावश्च हनूमतिकृतालयाः। दृष्ट्वैव सागरं वीक्ष्य सीदन्तीं कपिवाहिनीं समाश्वास्य महाबाहुः योजनानां शतं प्लुतः। दर्शयित्वा पुरीं लङ्कां रावणान्तःपुरं तदा दृष्ट्वा सम्भाषिता चापि सीता ह्याश्वासिता तथा। सेनाग्रगा मन्त्रिसुताः किङ्करा रावणात्मजः ये ते हनुमता तत्र ह्येकेन विनिपातिताः। भूयो बन्धाद्विमुक्तेन भाषयित्वा दशाननं लङ्का भस्मीकृता येन पावकेनेव मेदिनी। न कालस्य न शक्रस्य न विष्णोः वित्तपस्य च कर्माणि तानि श्रूयन्ते यानि युद्धे हनूमतः। ये तस्य बाहुवीर्येण लङ्का सीता च लक्ष्मणः प्राप्ता मया जयश्चैव राज्यं मित्राणि बान्धवाः। हनुमान् यदि नो न स्यात् वानराधिपतेः सखा प्रवृत्तिमपि को वेत्तुं जानक्याः शक्तिमान् भवेत्। किमर्थं वाल्यनेनैव सुग्रीवप्रियकाम्यया तदा वैरे समुत्पन्ने न दग्धो विरुधो यथा। न हि वेदितवान् मन्ये हनूमान् आत्मनो बलं यद्दृष्टवान् जीवितेष्टं क्लिश्यन्तं वानराधिपम्। एतन्मे भगवन् सर्वं हनूमति महामतौ विस्तरेण यथा तत्त्वं कथयामरपूजिता। राघवस्य वचः श्रुत्वा हेतुयुक्तं ऋषिस्तदा हनूमतः समक्षं तम् इदं वचनमब्रवीत्। सत्यमेतत् रघुश्रेष्ठ यद्ब्रवीषि हनूमतः न बले विद्यते तुल्यः न गतौ न मतौ परः। अमोघशापैः शापस्तु दत्तोऽस्य ऋषिभिः पुरा न वेत्ता हि बलं येन बली सन्नरिमर्दनः। बाल्येष्वेतेन यत्कर्म कृतं राममहाबला तन्न वर्णयितुं शक्यम् इति बाल्यतयास्यते।
यदि वास्ति ह्यभिप्रायः तच्छ्रोतुं तव राघव समाधाय मतिं राम निशामय वदाम्यहम्। सूर्यदत्तवरस्वर्णः सुमेरुर्नाम पर्वतः यत्र राज्यं प्रशास्तस्य केसरी नाम वै पिता। तस्य भार्या बभूवैषा ह्यञ्जनेति परिश्रुता जनयामास तस्यां वै वायुरात्मजमुत्तमम्। शालिशूकनिभाभासं प्रासूतामुं तदाञ्जना फलान्याहर्तुकामा वै निष्क्रान्ता गहनेचरा। एष मातुर्वियोगाच्च क्षुधया च भृशार्दितः रुरोद शिशुरत्यर्थं शिशुः शरवणे यथा। तदोद्यन्तं विवस्वन्तं जपापुष्पोत्करोपमं ददर्श फललोभाच्च ह्युत्पपातरविं प्रति। बालार्काभिमुखो बालः बालार्कैव मूर्तिमान् ग्रहीतु कामो बालार्कं प्लवतेऽम्बरमध्यगः। एतस्मिन् प्लवमाने तु शिशुभावे हनूमति देवदानवयक्षाणां विस्मयः सुमहान् अभूत्। नाप्येवं वेगवान् वायुः गरुडो वा मनस्तथा यथायं वायुपुत्रस्तु क्रमतेऽम्बरमुत्तमम्। यदि तावच्छिरोरस्य त्वीदृशो गतिविक्रमः यौवनं बलमासाद्य कथं वेगो भविष्यति। तम् अनुप्लवते वायुः प्लवन्तं पुत्रमात्मनः सूर्यदाहभयाद्रक्षन् तुषारचयसीतलः। बहुयोजनसाहस्रं क्रमत्येष गतोऽम्बरं पितुर्बलाच्च बाल्याच्च भास्कराभ्यासमागतः। शिशुरेष त्वदोषघ्नः इति मत्वा दिनेश्वरः कार्यं चात्र समायत्तम् इत्येवं न ददाह सः। यमेव दिवसं ह्येषः ग्रहीतुं भास्करं प्लुतः तमेव दिवसं राहुः जिघृक्षति दिवाकरम्। अनेन स परामृष्टः रामसूर्यरथोपरि अपक्रान्तस्ततस्त्रस्तः राहुश्चन्द्रार्कमर्दनः। स इन्द्रभवनं गत्वा सरोषः सिंहिकासुतः अब्रवीद्भ्रुकुटिं कृत्वा देवं देवगणैर्वृतम्। बुभुक्षापनयं दत्वा चन्द्रार्कौ मम वासव किमिदं तत्त्वया दत्तम् अन्यस्य बलवृत्रहन्। अद्याहं पर्वकाले तु जिघृक्षुः सूर्यमागतः अधान्यो राहुरासाद्य जग्राह सहसा रविम्। स राहोर्वचनं श्रुत्वा वासवः सम्भ्रमान्वितः उत्पपातासनं हित्वा
चोद्वहन् काञ्चनीं स्रजम् ततः कैलासकूटाभं चतुर्दन्तं मदश्रवं शृङ्गारधारिणं प्रांशुं स्वर्णघण्टाट्टहासिनम् इन्द्रः करीन्द्रमारुह्य राहुं कृत्वा पुरःसरं प्रायाद्यत्राभवत् सूर्यः सहानेन हनूमता अथातिरभसेनागात् राहुरुत्सृज्य वासवम् अनेन च स वै दृष्टः प्रधावन् शैलकूटवत् ततः सूर्यं समुत्सृज्य राहुं फलमवेक्ष्य च उत्पपात पुनर्व्योम ग्रहीतुं सिंहिकासुतम् उत्सृज्यार्कम् इमं राम प्रधावन्तं प्लवङ्गमम् अवेक्ष्यैवं परावृत्य मुखशेषः पराङ्मुखः इन्द्रम् आशंसमानस्तु त्रातारं सिंहिकासुतः इन्द्र इन्द्रेति सन्त्रासातु मुहुः मुहुः अभाषत राहोर्विक्रोशमानस्य प्रागेवालक्षितं स्वरं श्रुत्वेन्द्रोवाच मा भैषीः अहमेनं निषूदये ऐरावतं ततो दृष्ट्वा महत् तदिदमित्यपि फलं मत्वा हस्तिराजम् अभिदुद्रावमारुतिः तथास्य धावतो रूपम् ऐरावतजिघृक्षया मुहूर्तम् अभवद्घोरम् इन्द्राग्न्योरिव भास्वरम् एवम् आधावमानं तु नातिक्रुद्धः शचीपतिः हस्तान्तादतिमुक्तेन कुलिसेनाभ्यताडयत् ततो गिरौ पपातैषः इन्द्रवज्राभिताडितः पतमानस्य चैतस्य वामो हनुरभज्यत तस्मिंस्तु पतिते बाले वज्रताडनविह्वले चुक्रोधेन्द्राय पवनः प्रजानाम् अहिताय सः प्रचारं स तु सङ्गृह्य प्रजास्वन्तर्गतः प्रभुः गुहां प्रविष्टः स्वसुतं शिशुमादाय मारुतः विण्मूत्राशयमावृत्य प्रजानां परमार्तिकृतो रुरोध सर्वभूतानि यथा वर्षाणि वासवः वायुप्रकोपाद्भूतानि निरुच्छ्वासानि सर्वतः सन्धिभिर्भिद्यमानैश्च काष्ठभूतानि जग्निरे निस्वाध्यायवषट्कारं निष्क्रियं धर्मवर्जितं वायुप्रकोपात् त्रैलोक्यं निरयस्थमिवाभवत् ततः प्रजाः स गन्धर्वाः स देवासुरमानुषाः प्रजापतिं समाधावन् दुःखिताश्च सुखेच्छया ऊचुः प्राञ्जलयः देवाः महोदरनिभोदराः त्वया तु भगवन् सृष्टाः प्रजानाथ चतुर्विधाः त्वया दत्तोऽयमस्माकं
आयुषः पवनः पतिः सोऽस्मान् प्राणेश्वरो भूत्वा कस्मादेषोऽद्य सत्तमा रुरोध दुःखं जनयन् अन्तःपुर इव स्त्रियः तस्मात् त्वां शरणं प्राप्ताः वायुनोपहता वयम् वायुसंरोधजं दुःखम् इदं नो नुद दुःखहन् एतत् प्रजानां श्रुत्वा तु प्रजानाथः प्रजापतिः कारणादिति चोक्त्वासौ प्रजाः पुनरभाषत यस्मिंश्च कारणे वायुः चुक्रोध च रुरोध च प्रजाः शृणुध्वं तत्सर्वं श्रोतव्यं चात्मनः क्षमम् पुत्रस्तस्यामरेशेन इन्द्रेणाद्य निपातितः राहोर्वचनमास्थाय ततः स कुपितो निलः अशरीरः शरीरेषु वायुश्चरति पालयन् शरीरं हि विना वायुं समतां याति दारुभिः वायुः प्राणः सुखं वायुः वायुः सर्वमिदं जगत् वायुना सम्परित्यक्तं न सुखं विन्दते जगत् अद्यैव च परित्यक्तं वायुना जगदायुषा अद्यैव ते निरुच्छ्वासाः काष्ठकुड्योपमाः स्थिताः तद्यामस्तत्र यत्रास्ते मारुतोरुप्रदोहिनः मा विनाशं गमिष्यामः अप्रसाद्यादितेः सुताः ततः प्रजाभिः सहितः प्रजापतिः सदेव गन्धर्वभुजङ्गगुह्यकैः जगाम तत्रास्यति यत्र मारुतः सुतं सुरेन्द्राभिहतं प्रगृह्य सः ततोऽर्कवैश्वानरकाञ्चनप्रभं सुतं तदोत्सङ्गगतं सदा गतेः चतुर्मुखो वीक्ष्य कृपामथाकरोत् स देव गन्धर्व ऋषि यक्षराक्षसैः इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 35 सर्गः।